श्री दुर्गा सप्तश्लोकी ओम श्री गुरुभ्यो नमः ओम नमः चंडिकायै ओम श्री दुर्गायै नमः अत सप्तश्लोकी दुर्गा mm. शिव उवाच देवी त्वं भक्तसुलभे सुलभे सर्व कार्य विधायिनी कलौ हि कार्यसिद्ध्यर्थम् उपायं ब्रूहि यत्नतः देव्युवाच शृणुदेव प्रवक्ष्यामि कलौ सर्वेष्टसाधनं मया तवैव स्नेहेनाप्यम्बा स्तुतिः प्रकाश्यते अस्य श्रीदुर्गासप्तश्लोकी स्तोत्रमन्त्रस्य नारायणऋषिः अनुष्टुप्न्तः श्रीमहाकाली महालक्ष्मी महासरस्वत्यो देवताः श्रीदुर्गाप्रीत्यर्थं सप्तश्लोकी दुर्गापाठे विनियोगः ओ ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति दुर्गे स्मृता हरसि भीतिमशेषजन्तो ओम् स्वस्थै स्मृता मतिमतीव शुभां तदासीः धारित्र्यदुःखभयहारिणी का त्वदन्याः सर्वोपकारकरणाय सदात्र चित् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्रयम्बके देवी नारायणि नमोस्तु ते शरणागत दीनार्थ परित्राणपरायणे सर्वस्याति हरे देवि देवी नमोस्तु ते सर्वस्वरूपे सर्वेशे समन्विते भयेभ्यस्त्राहि नो देवी दुर्गे देवी नमोऽस्तु ते रोगा न सकलानभीष्टान् त्वमाश्रितानां न विपन्नराणां त्वमाश्रिता ह्याश्रयतां प्रयान्ति सर्वबाथा प्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यम् अस्मत् वैरिविनाशनम् इति श्रीदुर्गासप्तश्लोकी सम्पूर्णम्